इतः परम् इदानीं मनोरमायाः मूलग्रन्थस्य व्याख्यानं यद् व्याख्यातं ततः अग्रे हाँ गुणपरत्वात् इत्युक्ते ऋतोङि सर्वनामस्थानयोः इदं सूत्रम् अष्टाध्याय्याम् अचिररितः इति सूत्रापेक्षया परं वर्तते। अत्र गुणादेशः परत्वात् प्राप्तः तस्मात् जसि रादेशः वक्तव्यः इति वार्तिकारेण उक्तम्। हाँ रादेशः वक्तव्यः चेत् अचिररितः यदा परत्वात् बाध्यबाधक भावः अपेक्षते तदा अचिररितः इति सूत्रेण रेफादेशः अपि प्राप्तः। ऋतोङि सर्वनामस्थानयोः इति सूत्रेण गुणादेशः अपि प्राप्तः। तर्हि उभयोः शास्त्रयोर्मध्ये कतरेण शास्त्रेण अत्र आदेशः स्यात् इत्याकाङ्क्षायां परत्वात् गुणादेश एव भवेत्। किन्तु इष्यते तु रादेशः रादेशः इष्यते। तस्मात् वार्तिकारेण आरब्धं तिसृ शब्दस्य रादेशो वक्तव्यः गुणपरत्वात्। तिसृ शब्दस्य जस्युपसंख्यानं रादेशस्य इति वार्तिकं वर्तते। तिसृ शब्दस्य जस्युपसंख्यानं रादेशस्य इति भाष्ये अचिररितः इति सूत्रस्य भाष्ये इदं वार्तिकम् अस्ति। अन्ते भगवता भाष्यकृता इदं वार्तिकं प्रत्याख्यातं यतोहि अत्र परत्वात् गुणः रादेशं बाधितुं न शक्नोति, विप्रतिषेधः न वर्तते। इदम् अवगतम्? हाँ अस्य इदं वार्तिकं बाध विशेष चिंता पक्षाभिप्रायेण इदं वार्तिकम् आरब्धं। बाध्य सामान्य चिंता पक्षाभिप्रायेण त्रिजवत् कोष्टुः इति सूत्रस्थ बाध्य सामान्य चिंता पक्षमाश्रित्य इदं वार्तिकं प्रत्याख्यातम्। अवगतम्? इतः परं गुणदीर्घ उत्वानाम् अपवादः इति यद् वाक्यं वर्तते तस्य वाक्यस्य व्याख्यानं कुर्वता काशिकाकारेण न्यासकारेण च अर्थः उक्तः यत् अत्र अपवाद शब्दः बाधकत्वोपलक्षकः अर्थात् गुणदीर्घ उत्वानाम् अपवादः इति वाक्य घटक अपवाद शब्दस्य अपवादः न अर्थः अपितु बाधक इत्यर्थः। बाधक अपवादयोर्मध्ये कः भेदः? बाधकत्वं व्यापक धर्मः, अपवादत्वं व्याप्य धर्मः। यत्र अपवादत्वं न भवति तत्रापि बाधकत्वं भवति। यत्र बाधकत्वं वर्तते तत्र नूनम् अपवादत्वं स्यात् इति नियमः न वर्तते। यथा परत्वात् यत्र बाध्यबाधक भावः तत्र बाधकत्वम् अस्ति न वा? अस्ति। बहुवचने झल्लेत् इति एत्वविधौ बाधकत्वम् अस्ति न वा? किन्तु अपवादत्वं न वर्तते। अतः बाधकत्वं व्यापक धर्मः, अपवादत्वं व्याप्य धर्मः। यथा घटत्वं व्याप्य धर्मः, द्रव्यत्वं व्यापक धर्मः, एवं खलु? तर्हि अपवाद शब्दस्य अर्थः बाधकत्वम् इति वर्तते। कुतः? व्याप्य धर्मावच्छिन्न वाचक शब्दस्य व्यापक धर्मावच्छिन्नार्थ वाचकत्वं कदा संभवति? यदा
व्याप्य धर्मावच्छिन्नार्थ स्वीकारे किमपि बाधकं स्यात् तदा न अवगम्यते न घट शब्दस्य घटः घट शब्दस्य द्रव्यपरत्वं कदा अंगीक्रियते यदा घट शब्दस्य कम्बुग्रीवादिमान् अर्थः भवितुं न अर्हति तदा एव घट शब्दस्य किमपि अन्यत् द्रव्यम् अर्थः इति वक्तुं शक्यते न वा किन्तु यदा घट शब्दस्य कम्बुग्रीवादिमान् अर्थः संभवति तदा घट शब्दस्य घटातिरिक्त अन्य द्रव्ये शक्तिः अंगीक्रियते न अंगीक्रियते द्रव्यत्वं वर्तते द्रव्यत्वावच्छिन्नस्तु पटः अपि वर्तते किन्तु यदा घट शब्दस्य कम्बुग्रीवादिमान् अर्थः न संभवति तदा घट शब्दस्य कः अर्थः अन्य द्रव्य परता घट शब्दस्य स्वीकर्तव्या घट शब्दस्य अन्यत् किमपि द्रव्यम् अर्थः वर्तते इति स्वीकर्तव्यं यथा सिंहो माणवकः अत्र सिंह शब्दस्य सिंहत्वावच्छिन्न सिंहरूपः अर्थः न संभवति तस्मात् सिंह शब्दस्य सिंह सदृशः अर्थः अंगीक्रियते कथं न संभवति इति अग्रे भवन्तः पठिष्यन्ति पठितवन्तः वा स्युः माणवकः इति पदं वर्तते खलु माणवक पदार्थेन साकं सिंह पदार्थस्य अभेदान्वयः न संभवति अतः सिंह शब्दस्य सिंह रूपः अर्थः न अभिप्रेतः अपितु सिंह सदृशार्थ परत्वं सिंह शब्दस्य स्वीक्रियते अत्रापि गुण दीर्घ उत्वानाम् अपवादः अत्र अपवाद शब्दस्य अर्थः न अपवादः अपितु बाधक इत्यर्थः कुतः अपवाद शब्दस्य कः अर्थः यह अर्थः अत्र न प्रसिद्ध्यति तस्मात् कारणात् अपवाद शब्दस्य बाधकत्व रूपः अर्थः काशिकाकारैः न्यासकारैश्च स्वीकृतः इति प्रश्नः अस्य प्रश्नस्य अहं पश्चात् मनोरमां पाठयित्वा उत्तरं वदिष्यामि किन्तु गुणदीर्घ उत्वानाम् अपवादः इत्यत्र अपवाद शब्दः बाधकत्वोपलक्षकः उपलक्षणं नाम स्वबोधकत्वे सति स्वेतर बोधकत्वम् उपलक्षणत्वम् तर्हि अपवाद शब्दः आत्मानं बोधयन् बाधक रूपम् अर्थमपि बोधयति एवं खलु तर्हि अपवाद शब्दस्य अर्थः अपवादः बाधकश्च तर्हि अचिररितः इति सूत्रेण विधीयमानः रेफादेशः दीर्घोत्वयोः अपवादः किन्तु गुणस्य न अपवादः अपितु गुणस्य बाधकः वर्तते परत्वात् तस्मात् अपवाद शब्दः बाधकत्वोपलक्षकः तर्हि सवर्ण दीर्घं प्रति उत्वं प्रति रादेशस्य अपवादता वर्तते ऋतोङि सर्वनाम स्थानयोः इति सूत्रेण विधीयमान गुणं प्रति बाधकता वर्तते अपवादता नास्ति इति कस्य मतं काशिकाकारस्य न्यासकारस्य च इदं कथनं वर्तते तन्निर्मूलं क्लिष्टञ्च अस्ति तन्निर्मूलं क्लिष्टञ्च काशिकाकारस्य न्यासकारस्य च इदं वचनं न प्रामाणिकं वर्तते अथ च एतादृश अपवाद शब्दस्य अर्थ स्वीकारे क्लिष्टता च वर्तते इति मनोरमाकारस्य आशयः निर्मूलं कुतः वर्तते तर्हि उच्यते मूलं कुतः नास्ति मूलम् अस्ति गुणस्य
बाधकत्वं न वर्तते, गुणस्य बाधकः भवति अचिररितः इति सूत्रं गुणं प्रति अपवादः न भवति, अपितु पूर्वविप्रतिषेधेन गुणं बाधते। अत्र निर्मूलता कथम अस्ति? मूलं वर्तते, यतो हि वार्तिके वार्तिककारेण तिसृशब्दस्य रादेशो वक्तव्यः गुणपरत्वात् इति वार्तिकम् उक्तं खलु। तर्हि इदमेव वार्तिकं मूलं भविष्यति, तर्हि निर्मूलत्वं कुतः वर्तते? तर्हि शब्दरत्नकारैः तस्य समाधानम् उच्यते यत् इदमपि वार्तिकं बाध्य सामान्य चिंतापक्षे एव मूलं भवितुमर्हति, किन्तु बाध्य सामान्य चिंतापक्षस्तु भवद्भिः न स्वीकृतः, बाध्य विशेष चिंतापक्षः अंगीकृतः। बाध्य विशेष चिंतापक्षस्य असिद्धान्तेन बाध्य सामान्य चिंतापक्षस्यैव सिद्धान्तेन बाध्य सामान्य चिंतापक्षः भाष्ये भगवता भाष्यकृता खंडितो वर्तते। तस्मात् तस्मिन् पक्षे अस्य वार्तिकस्य प्रत्याख्यातत्वात् इदं वार्तिकं मूलं भवितुं न अर्हति। पठन्तु इदानीं। यत्तु व्याचक्ष्युः अपवाद शब्दो बाधकत्वोपलक्षकः पूर्वविप्रतिषेधेन गुणमपि बाधते इत्याशयः इति निर्मूलं क्लिष्टञ्च। एवं खलु। इदानीं निर्मूलं क्लिष्टञ्च इत्यस्य शब्दरत्नग्रन्थः। जसि रादेशो वक्तव्या गुणपरत्वात् इत्येतत् सूत्रस्थं वार्तिकं मूलमिति न वाच्यं। बाध्य सामान्य चिन्तामाश्रित्य तत्प्रत्याख्यानस्य तद्वत्सूत्रे भाष्ये ध्वनितत्वेन तस्य दृढमूलत्व अभावः। बाध्य सामान्य चिंतापक्षे एव तस्य वार्तिकस्य मूलत्व औचित्याच्च इत्यपि शब्दरत्नग्रन्थे अस्ति खलु। बाध्य सामान्य चिन्ताश्रयणे एव तस्य मूलत्वौचित्याच्च अतः मूलं न वर्तते। मूलाभावेपि तथा व्याख्यानं क्रियते चेत् क्लिष्टता वर्तते। अत्र इदं शब्दरत्नग्रन्थः मनोरमा ग्रन्थः अवगतः खलु। अत्र प्रश्नः अस्ति कश्चन? स्वीकृतः, अतः वार्तिकं प्रत्याख्यातम् अस्ति। वार्तिकं प्रत्याख्यातं चेत् प्रत्याख्यातं वार्तिकं कथम् अत्र प्रमाणं भवितुमर्हति? न भवितुमर्हति। अतः पूर्व न न न न वार्तिकस्य बाध्य सामान्य चिंतापक्षे खंडनं वर्तते, वार्तिकं न स्वीकरणीयम् इत्यर्थः। तर्हि वार्तिकस्य स्वीकार एव नास्ति, तर्हि इदं प्रत्याख्यातं वार्तिकं प्रमाणं भवितुं न अर्हति इति आशयः। अवगतम्? अत्र काशिकाकाराणां कः आशयः, मनोरमाकाराणां च कः आशयः इति चेत् मया यथा काशिकाकाराणां तात्पर्यम् अवगतं तथा उच्यते। काशिकाकाराणाम् आशयः यत् व्यापकतावत् विषयताकशास्त्रस्य व्याप्यतावत् विषयताकशास्त्रेण बाधः इति अयमेव अपवाद पदार्थः। यत् कर्तृकावश्य प्राप्तौ यो विधि आरभ्यते सः अपवादः इति अपवाद पदार्थः। तर्हि यत् कर्तृक आवश्य प्राप्तौ यो विधिः आरभ्यते स एव विधिः अपवादः इति कथनेन व्यापकतावत् विषयताकशास्त्रस्य व्याप्यतावत् विषयताकशास्त्रेण
बाधः एव अपवाद पदार्थः। अत्र रादेशः गुणं प्रति अपवादः भवितुं न अर्हति। कुतः इति चेत् यत्र तद्व्यक्तित्वेन रूपेण व्यापकतामादाय बाध्यबाधकभावः, अन्यतरत्वेन रूपेण वा व्यापकतामादाय बाध्यबाधकभावः, अन्यतमत्वेन रूपेण व्यापकतामादाय वा बाध्यबाधकभावः, तत्र उदासीनस्य शास्त्रस्य प्रवेशः तदा उभयशास्त्रं प्रति बाधकत्वं स्यात्। यथा इको यणचि अकस्सवर्णे दीर्घः इत्यनयोः, इको यणचि आद्गुणः इत्यनयोः शास्त्रयोः अपवादत्वात् बाधकम् अकस्सवर्णे दीर्घ इति शास्त्रं भवति। कुतः भवति? यत्र यत्र अकस्सवर्णे दीर्घ इति शास्त्रस्य प्राप्तिः तत्र सर्वत्रापि अन्यतर शास्त्रस्य प्राप्तिः वर्तते, एवं खलु? अतः उभयमपि शास्त्रम् अन्यतरत्वेन व्यापकत्वमादाय अकस्सवर्णे दीर्घ इति शास्त्रं बाधते। वृद्धिरेचि इति शास्त्रं कस्य शास्त्रस्य बाधकम्? केवलम् आद्गुणः इत्यस्यैव बाधकम्। इदानीम् आद्गुणः इको यणचि इत्यनयोः उभयोः शास्त्रयोः वृद्धिरेचि इति शास्त्रं बाधकं भवतु। कुतः? यत्र यत्र वृद्धिरेचि इति शास्त्रस्य प्राप्तिः वर्तते तत्र तत्र आद्गुणः इको यणचि इति अन्यतर शास्त्रस्य प्राप्तिः अस्ति न वा? अस्ति। तर्हि अन्यतरत्वेन रूपेण व्यापकत्वमादाय वृद्धिरेचि इति शास्त्रम् उभयोः शास्त्रयोः बाधकः भवतु इति यदि स्वीक्रियते तर्हि इको यणचि इति शास्त्रं प्रत्यपि वृद्धिरेचि इति शास्त्रस्य अपवादता व्यवहारापत्ति स्यात्। एवमेव यत्र उभयोः शास्त्रयोः अन्यतरत्वेन रूपेण बाधकत्वं तत्र एकम् अन्यतपि शास्त्रं योजयित्वा अन्यतमत्वेन रूपेण त्रयाणां बाधकत्वं स्यात्। यथा इको यणचि आद्गुणः इति शास्त्रद्वयस्य बाधः भवति अकस्सवर्णे दीर्घः, तद्वत् इको यणचि आद्गुणः अचिस्नु धातु भ्रुवां यवोः यङ्गुवङ्गौ इति शास्त्रत्रयस्यापि अकस्सवर्णे दीर्घः इति सूत्रेण बाधः भवतु। यतोहि यत्र यत्र अकस्सवर्णे दीर्घः इति शास्त्रस्य प्राप्तिः तत्र सर्वत्रापि अन्यतम शास्त्रस्य प्राप्तिः अस्ति न वा? अस्ति न वा? प्राप्तिः अस्ति। तथा सति अपवादत्वं भवेत्। अचिस्नु काशिकाकारस्य न्यासकारस्य च कः अभिप्रायः एवञ्च प्रक्रियाकौमुदीकारस्य यत्र एकस्य अपवादता भवति एकं वृद्धिं प्रति तत्र तद्व्यक्तित्वेन रूपेण व्यापकता गृह्यते खलु, तद्व्यक्तेः एव व्यापकत्वं वर्तते, अतः तद्व्यक्तित्वं व्यापकतावच्छेदकम्। एवमेव यत्र उभयोः शास्त्रयोः बाधकत्वम् इष्यते तत्र अन्यतरत्वं भवति व्यापकतावच्छेदकम्। यत्र त्रयाणां शास्त्राणां बाधकत्वं तत्र अन्यतमत्वं भवति व्यापकतावच्छेदकम्। अत्र यथा अकस्सवर्णे दीर्घः इति शास्त्रम् उभयोः शास्त्रयोः बाधकः भवति अपवादत्वात्, तर्हि अकस्सवर्णे दीर्घ इति शास्त्रस्य प्राप्तियोग्यस्थले अन्यतर शास्त्रस्य अवश्यं प्राप्तिः वर्तते। अतः यत् कर्तृक इत्युक्ते आद्गुणः इको यणचि इति अन्यतर शास्त्र कर्तृक आवश्य प्राप्तौ अकस्सवर्णे दीर्घः इति शास्त्रम् आरभ्यते। अतः अकस्सवर्णे दीर्घ इति शास्त्रम् उभयोः शास्त्रयोः अपवादः भवति। अत्र आद्गुणः इत्यस्य अपवादः वर्तते वृद्धिरेचि।
तद् तद् उपपादयामि। एवमेव अत्र आद्गुणः इको यणचि अचिस्नु धातु भ्रुवां यवोः यंगुवंगौ इति शास्त्र इति अन्यतम शास्त्र कर्तृक आवश्य प्राप्तौ अकस्तवर्णे दीर्घः इति शास्त्रस्य आरंभः वर्तते। यतो हि यत्र यत्र तदेव इदानीं शङ्का प्रश्नः शङ्का याः उत्थितिः सम्भवति खलु। शङ्कायाः इत्युक्ते गुरुचरणः अन्यतमत्वेन बाधक व्यापकत्वमादाय त्रयाणामपि शास्त्राणाम् अपवादत्वं प्राप्तं। तत्र सिद्धान्ते अन्यतरत्वेन इव रूपेण व्यापकत्वम् इष्यते, अन्यतमत्वेन रूपेण व्यापकत्वं नेष्यते। एवमेव यत्र तद्व्यक्तित्वेन रूपेण व्यापकत्वं मादाय उत्सर्गापवाद भावः इष्यते, तत्र अन्यतरत्वेन रूपेण व्यापकत्वं न ग्राह्यम्। अन्यथा आद्गुणः इति शास्त्रं प्रति यथा वृद्धिरेचि इत्यस्य अपवादता, तद्वत् आद्गुणः इको यणचि इति शास्त्रं प्रत्यपि अपवादता स्यात्। अतः एतेन किमागतं, यत्र तद्व्यक्तित्वेन रूपेण व्यापकत्वमादाय अपवादता इष्यते, तत्र अन्यतरत्वं व्यापकतावच्छेदकं न ग्राह्यम्। यत्र अन्यतरत्वेन रूपेण व्यापकत्वमादाय अपवादता इष्यते, तत्र अन्यतमत्वं व्यापकतावच्छेदकं न ग्राह्यम्। एवञ्च यत्र एतत् सूत्रत्रय वृत्ति अन्यतमत्वेन रूपेण व्यापकत्वमादाय अपवादता इष्यते, तत्र एकम् उदासीनं शास्त्रं योजयित्वा शास्त्रचतुष्टय वृत्ति अन्यतमत्वेन रूपेण व्यापकत्वमादाय अपवादता न स्वीकरणीया इति। तथा सति अपवाद पदार्थः तथा वर्णनीयः येन एतादृशस्य अर्थस्य लाभः स्यात्। यतो हि कथनमात्रेण वस्तुः सिद्धिः न भवति खलु। अपवाद पदार्थः तथा वर्णनीयः यत्र तद्व्यक्तित्वमपि व्यापकतावच्छेदकतया प्राप्तम्, अन्यतरत्वमपि व्यापकतावच्छेदकतया प्राप्तं, तत्र तद्व्यक्तित्वमेव व्यापकतावच्छेदकं स्यात्, अन्यतरत्वं व्यापकतावच्छेदकं न स्यात् इति तथा अर्थः वर्णनीयः। तर्हि उच्यते यत् स्वघटक पद प्रयोज्य विषयता विशिष्ट विषयता स्वघटक पद प्रयोज्य विषयता विशिष्ट धर्मावच्छिन्न व्यापकतावद् विषयताक शास्त्रस्य स्वेन बाधः। वैशिष्ट्यञ्च स्वव्यापकतावच्छेदकत्व स्वव्यापकतावच्छेदका व्यापकत्व इत्युभय संबंधेन। यथा एकत्र समन्वयः स्वघटक पद प्रयोज्य विषयता विशिष्ट धर्मावच्छिन्न व्यापकतावत् विषयताक शास्त्रस्य स्वेन बाधः। वृद्धिरेचि इत्यनेन अत्र वैशिष्ट्य नियामकौ द्वौ सम्बन्धौ स्वव्यापकतावच्छेदकत्व स्वव्यापकतावच्छेदक अव्यापकत्व इत्युभय सम्बन्धेन। वृद्धिरेचि आद्गुणः इति उत्सर्गापवाद भावस्थले समन्वयः क्रियते। स्वपदेन यस्य शास्त्रस्य अपवादत्वम् अभीप्सितं तत् स्वपदेन ग्राह्यम्। वृद्धिरेचि इति शास्त्रस्य अपवादत्वेन ग्रहणम् इष्यते। अतः स्वं वृद्धिरेचि इति शास्त्रं स्वघटक पदम् एचि इति पदं स्वघटक पद प्रयोज्य विषयता विशिष्टः धर्मः तद्व्यक्तित्वमेव भवति, न तु अन्यतरत्वम्। कुतः? तद्व्यक्तित्वस्य व्यापकः धर्मः भवति अन्यतरत्वम्, अन्यतरत्वस्य व्यापकः धर्मः भवति अन्यतमत्वम्। एवं खलु। तर्हि यत्र तद्व्यक्तित्वेन रूपेण उत्सर्गापवादभावः, तत्र व्यापकतावच्छेदक तद्व्यक्तित्वम् अन्यतरत्वम्, एतद् उभयमपि प्राप्तं वर्तते। तर्हि अत्र स्वव्यापकतावच्छेदक इत्यनेन यदि तद्व्यक्तित्वं गृह्यते, तथा सति तद् व्यापकत्वमेव वर्तते अन्यतरत्वे।
अव्यापकत्वं न वर्तते। अतः प्रथम संबंधेन वैशिष्ट्येपि द्वितीयः संबंधः न गतः। अतः तादृशस्थले अन्यतरत्वं व्यापकतावच्छेदक धर्मः स्वीकर्तुं न शक्यते। विषयता विशिष्टः धर्मः वृद्धिरेचि इति शास्त्र घटक एचि इति पद प्रयोज्य शाब्दबोधीय विषयता विशिष्टः धर्मः अन्यतरत्वं न भवति, तद्व्यक्तित्वमेव भवति। यतोहि विषयता वैशिष्ट्यं धर्मे स्वव्यापकतावच्छेदकत्व स्वव्यापकतावच्छेदक अव्यापकत्व उभय संबंधेन वक्तव्यं। तथा सति प्रथम संबंधेन एचि इति पद प्रयोज्य शाब्दबोधीय विषयता वैशिष्ट्यं अन्यतरत्वे वर्तते। स्वव्यापकत्वं विषयता एचि इति पद प्रयोज्य शाब्दबोधीय विषयता तादृश विषयता व्यापकत्वं अन्यतरत्वे अस्ति। प्रथम संबंधेन वैशिष्ट्यं वर्तते। द्वितीयः संबंधः वर्तते स्वव्यापकतावच्छेदक अव्यापकत्व। अत्र द्वितीय संबंध घटक स्वव्यापकतावच्छेदक पदेन तद्व्यक्तित्वं तद्व्यापकत्वमेव अन्यतरत्वे अस्ति, अव्यापकत्वं न वर्तते। अतः एतादृश स्थले अन्यतरत्वेन रूपेण व्यापकत्वमादाय न बाध्यबाधक भावः। एवमेव यत्र अचिस्नु धातु भ्रुवां यवोः यङ्गु अङ्गौ इत्यस्यापि अपवादता स्यात्, तथा सति नियाम इत्यादौ सवर्ण दीर्घ एव स्यात्, न तु अचिस्नु धातु भ्रुवां यवोः यङ्गौ अङ्गौ इति सूत्रेण यङादेशः इति दोषः स्यात् खलु। तादृश स्थलेपि इदानीं दोषः वार्यते। कुतः? अत्र अन्यतरत्वमपि व्यापकतावच्छेदकं भवति, अन्यतमत्वमपि व्यापकतावच्छेदकः भवितुमर्हति। तत्र स्वम् इत्युक्ते अपवादत्वेन अभीप्सित शास्त्रम् अकस्सवर्णे दीर्घः इति शास्त्रं तद् घटकं पदम् अनुवृत्तम् अचीति पदम्। तर्हि अचीति पद प्रयोज्य शाब्दबोधीय विषयता वैशिष्ट्यम् अन्यतरत्व धर्मे एव वर्तते, अन्यतमत्व धर्मे न वर्तते। यतोहि स्वव्यापकतावच्छेदकत्वम् अन्यतरत्वे अन्यतमत्वे उभयत्रापि अस्ति। अत्र द्वितीय संबंध घटक स्वव्यापकतावच्छेदक पदेन अन्यतरत्वं गृहीतं, तद् व्यापकत्वमेव वर्तते, अन्यतमत्वे अव्यापकत्वं नास्ति इति कृत्वा अत्र अन्यतरत्वेनैव रूपेण बाध्यबाधक भावः, तेन लक्षाणां सिद्धिः भवति। अत्र गुणदीर्घ उत्वानाम् अपवादः इत्यत्र अन्यतमत्वेन अन्यतरत्वेन च बाध्यबाधक भावः इति वक्तव्यं खलु। अत्र यदि एतात् पूर्वस्थले इष्टानुरोधेन एतादृशः अर्थः अङ्गीक्रियते चेत् अत्र अचिररितः इति शास्त्रेण विधीयमानस्य रादेशस्य दीर्घ उत्वं प्रत्येव अपवादता स्यात्। इदानीम् अन्यतमत्वेन रूपेण बाधकत्वं स्वीकर्तुं न शक्यते। कुतः? अत्र व्यापकतावच्छेदकम् अन्यतरत्वमपि भवति, अन्यतमत्वमपि भवति। तर्हि अत्र व्यापकतावच्छेद द्वितीय स्वव्यापकतावच्छेदक स्वव्यापकतावच्छेदक अव्यापकत्व इत्युभय संबंधेन स्वघटक पद प्रयोज्य विषयता वैशिष्ट्यं धर्मे वक्तव्यम्। अत्र प्रथम संबंधेन वैशिष्ट्यम् उभयत्रापि अस्ति, अन्यतरत्वेपि वर्तते, अन्यतमत्वेपि वर्तते। अर्थात् प्रथमयोः पूर्वसवर्णः ऋतोङि सर्वनामस्थानयोः ऋत उत इति शास्त्र घटक पद प्रयोज्य शाब्दबोधीय विषयता वृत्ति अन्यतमत्वेपि व्यापकतावच्छेदकत्वं वर्तते। एवञ्च प्रथमयोः पूर्वसवर्णः ऋत उत इति शास्त्र द्वय प्रयोज्य शाब्दबोधीय विषयता वृत्ति अन्यतरत्वेपि व्यापकतावच्छेदकत्वं वर्तते। अतः व्यापकतावच्छेदक पदेन अन्यतरत्वस्य अन्यतमत्वस्य च ग्रहणं कर्तुं शक्यते, किन्तु द्वितीय संबंधे अन्यतमत्वे न वर्तते। यतोहि व्यापकतावच्छेदकम् अन्यतरत्वं तद् व्यापकत्वमेव वर्तते, अन्यतरत्वे अव्यापकत्वं नास्ति। अतः अन्यतमत्वावच्छिन्न व्यापकतावत् विषयताक शास्त्राणां त्रयाणां प्रथमयोः पूर्वसवर्णे ऋतोङि सर्वनामस्थानयोः ऋत उत इति शास्त्रत्रयस्य त्रयाणां शास्त्राणां बाधकता न स्यात्। तस्मात् द्वयोः शास्त्रयोरेव बाधकता अत्र संभवति। प्रथमयोः पूर्वसवर्णे दीर्घः इति शास्त्रेण विधीयमान दीर्घं प्रति, अथ च ऋत उत इति शास्त्रेण विधीयमान
उदादेशं प्रत्येव अपवादता संभवति, यतोहि अत्र अन्यतरत्वेन रूपेण व्यापकत्वमादाय बाध्यबाधकभावः करणीयः इति काशिकाकाराणाम् आशयः। तस्मात् काशिकाकारैः न्यासकारैश्च अत्र विधिद्वयं प्रत्येव अपवादता वर्तते, गुणं प्रति अपवादता नास्ति। अतः किन्तु तस्यापि बाधकत्वम् इष्यते, तर्हि पूर्वविप्रतिषेधेन रादेशः गुणं बाधते इति काशिकाकारैः उक्तम्। दीक्षितस्य कः आशयः? दीक्षितैः उच्यते यत् शास्त्रत्रयस्यापि अपवादत्वात् अचिररितः इति शास्त्रं बाधकं वर्तते। तर्हि अत्र अन्यतरत्वेन बाधकत्वं न इष्यते, अपितु अन्यतमत्वेन रूपेण बाधकत्वम् इष्यते इति दीक्षितानाम् आशयः। तर्हि दीक्षितैः उच्यते यत् अत्र शास्त्रत्रयस्यापि अपवादता भवति, यतोहि द्वितीयः सम्बन्धः वर्तते खलु, स्वव्यापकतावच्छेदका व्यापकत्व, स्वव्यापकतावच्छेदका व्यापकत्व इति द्वितीयः सम्बन्धः अन्यतमत्वे न गच्छति, स्वव्यापकतावच्छेदक अन्यतरत्व व्यापकत्वमेव वर्तते, अव्यापकत्वं न वर्तते इति कृत्वा अन्यतमत्वेन रूपेण व्यापकत्वमादाय बाध्यबाधक भावः कर्तुं न शक्यते इति न, अपितु अचिररितः इति सूत्रघटक अचि इति पदं न अस्त्वावच्छेदेन अचां बोधकः, अपितु तत्तद विभक्ति घटक अचाम एव बोधकः वर्तते, न तु अस्त्वेन रूपेण अचां बोधकः। तत्तत् अचिररितः इति सूत्रघटक अचि इति पदम् अस्त्वावच्छिन्न वच्छिन्नस्य अर्थस्य बोधकः न, अपितु तत्तद विभक्ति घटक तत्तद विभक्ति घटक तद व्यक्तित्वावच्छिन्न अचः एव बोधकं वर्तते अचि इति पदम्। अस्त्वावच्छिन्न बोधकत्वं न वर्तते, अन्यथा द्वयोरपि अपवादता न स्यात्, यतोहि द्वयोः अपवादता न स्यात्। दीर्घस्य अपवादकता काशिकाकारैः अंगीक्रियते, ऋत उत इति सूत्रेण विधीयमान उदादेशस्य अपवादता च अंगीक्रियते। इदानीम् अनयोः शास्त्रयोः अप्राप्तियोग्यस्थले यत्र प्रथमयोः पूर्वसवर्णः ऋत उत इत्यनयोः शास्त्रयोः प्राप्तिः न वर्तते, तादृशस्थले ओसि ओसि विभक्तौ प्रियतिसा इत्यादौ टापि विभक्तौ च अचिरारितः इति सूत्रस्य सावकाशता स्यात्। एवञ्च तदप्राप्तियोग्यस्थले प्रथमयोः पूर्वसवर्णः अथ च ऋत उत इति शास्त्रद्वयस्यापि अप्राप्तियोग्यस्थले टापि अथ च ओसि अचिररितः इति सूत्रस्य चारितार्थेन इदानीं भवतान्नयेपि शास्त्रद्वयं प्रत्यपि अस्य अपवादता न स्यात्। अतः अचि सूत्रघटक अचीति पदं न विभक्तित्वावच्छेदेन विभक्ति घटक अचां बोधकः, अपितु तत्तद विभक्ति घटक तत्तद व्यक्तित्वावच्छिन्न अचामेव बोधकः वर्तते। तथा सति इदानीं शास्त्रत्रयस्यापि बाधकत्वं संभवति, न तु अन्यतमत्वेन तत्तद व्यक्तित्वेन रूपेण पूर्वम् अपवादता स्वीक्रियते। तर्हि इदानीं स्वातन्त्र्येण प्रथमयोः पूर्वसवर्ण इति सूत्रं प्रति अपवादता, स्वातन्त्र्येण इदानीं ऋतोङि सर्वनामस्थानयोः इति सूत्रेण विधीयमान गुणं प्रति अपवादता, स्वातन्त्र्येण ऋत उत इति सूत्रेण विधीयमान उदादेशं प्रति अपवादता। अपवादता यदा सिद्धा तदा बाध्य सामान्य चिंता पक्षे गुण दीर्घ उत्वानां बाधकः भवति अचिररितः इति सूत्रेण विधीयमानः रादेशः इति भट्टोजि दीक्षितस्य अभिप्रायः। अत्र बाध्य सामान्य चिंता पक्षः अतएव अंगीक्रियते यत् अयं पक्ष एव भाष्य सिद्धांत सिद्धः वर्तते। अतः काशिकाकारस्यापि काशिकाकाराः अपि एवं जानन्तः आसन्, भट्टोजि दीक्षिताः अपि एवं जानन्तः आसन्। अत्र छात्राणां क्लेशता न स्यात्, अतः सरलया गिरा
तथा अर्थः प्रतिपादितः वर्तते। अवगतम्? हाँ, पठन्तु। हाँ, गुरुजी ये हाँ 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 एवं तर्हि ओसि विद्यमानस्य अचः पुनः टा इत्यत्र विद्यमानस्य अचः ग्रहणं न भवति इत्यर्थः। हाँ तर्हि तत्र रादेशः कथं? दीक्षित नये तर्हि यणादेशेन गतार्थत्वात् तत्र इको यणचि इति सूत्रेण यणादेशः प्राप्तः वर्तते। अतः इदानीं रादेशः न भवति, तदापि यणादेशेन गतार्थत्वात् तत्र रादेश विधानार्थम् इदं सूत्रं नावश्यकं भवेत्। एवं खलु? हाँ, पठन्तु। यत्तु व्याचक्ष्युः अपवादशब्दः बाधकत्वोपलक्ष्यकः पूर्वविप्रतिषेधेन गुणमपि बाधते इति आशय इति तन्निर्मलं क्लिष्टं च। तत्त्वप्रकाशिकायां भूतिव्याख्यानस्य व्याख्यानभूतः ग्रन्थः तत्त्वप्रकाशिका। तत्र अचिररितः इति सूत्रेण अन्यतमत्वेन रूपेण बाधकत्वं न स्यात् अयं पक्षः उद्भावितः वर्तते। यतोहि तत्र शास्त्रत्रय प्रयोज्य शास्त्रत्रय घटक पद प्रयोज्य शाब्दबोधीय विषयतावृत्ति अन्यतमत्वं यथा व्यापकतावच्छेदकं भवति तद्वत् एकम् उदासीनमपि शास्त्रं गृह्यते। तर्हि इदानीं एतत् शास्त्र चतुष्टय वृत्ति अन्यतमत्वं व्यापकतावच्छेदकं न भवितुमर्हति। यतोहि स्वव्यापकतावच्छेदका व्यापकत्वं वक्तव्यं खलु। तर्हि अत्र शास्त्रत्रय वृत्ति अन्यतमत्वं व्यापकतावच्छेदकम् अस्ति। तद् व्यापकत्वमेव शास्त्र चतुष्टय वृत्ति अन्यतमत्वे वर्तते इति कृत्वा दोषः स्यात्। अतएव भूतिकारैः अचि इति सूत्र घटक विभक्ति पदं तत्तद विभक्ति घटक अचाम बोधकः न तु अस्त्वावच्छेदेन बोधकत्वम् अस्ति इति प्रतिपादितम्। एवं तद्रीत्या अत्र काशिकाकाराणाम् अथ च भट्टोजि दीक्षितानां मतम् उपपादयितुं शक्यते इति। एवं अग्रे पठन्तु। यदपि प्रक्रिया कौमुदी ग्रन्थस्य टीका ग्रन्थः वर्तते तस्याः टीकायाः कर्ता प्रसादकारः श्रीनारायणः एवं नाम वर्तते। शेषनारायणः एवं सम्यक्तया नाम न स्मर्यते, किन्तु प्रसाद टीका वर्तते। प्रसाद टीकाकारैः अत्र अपवादता एव न स्वीक्रियते। यतोहि पूर्वोक्तरीत्या तद्व्यक्तित्वस्यापि व्यापकत्वम् अन्यतरत्वे अस्ति, एवञ्च अन्यतरत्वस्य व्यापकत्वं वर्तते अन्यतमत्वे। अतः अन्यतरत्वमपि न स्वव्यापकतावच्छेदक अव्यापकम्, अन्यतमत्वमपि न स्वव्यापकतावच्छेदक अव्यापकम्। अतः उभय संबंधेन स्वघटक पद प्रयोज्य शाब्दबोधीय विषयता वैशिष्ट्यं व्यापकतावच्छेदक धर्मे न स्यात् इति कृत्वा अत्र अपवादता एव न संभवति। तस्मात् अपवाद शब्दः बाधकस्य बोधकः। बहुत्र बाधकस्य कृते अपवाद शब्दः प्रयुक्तः वर्तते। तस्मात् अपवाद शब्दः बाधकस्यैव बोधकः। एवञ्च पूर्व विप्रतिषेधेन गुणं बाधते रादेशः, पर विप्रतिषेधेन अत्र सवर्ण दीर्घ एवञ्च उत्वयोः बाधकत्वं वर्तते रादेशस्य। अत्र अस्ति प्रथमयोः पूर्वसवर्णः ऋत उत अचिररितः ऋतोङि सर्वनामस्थानयोः। तर्हि पूर्व विप्रतिषेधेन अचिररितः इति सूत्रेण विधीयमानः रादेशः गुणं बाधते, पर विप्रतिषेधेन विधीयमानः रादेशः अत्र दीर्घम् अथ च उदादेशं च बाधते इति प्रासादकारैः उक्तम्। तदपि न युक्तम्। भट्टोजि दीक्षितैः उच्यते तदपि न उक्तम्। यतोहि प्रसादकारैः तथा किमर्थम् उक्तम्? यत् अत्र अपवादता पूर्वोक्तरीत्या अपवादता न संभवति, किन्तु बाधकता तु इष्यते। तथा च विप्रतिषेधे परं कार्यम् इति सूत्रे परशब्दः इष्टवाची वर्तते। अतः लक्ष्यानुरोधेन क्वचित् पूर्व विप्रतिषेधेन बाधकत्वं, क्वचिच्च पर विप्रतिषेधेन बाधकत्वं। तर्हि दीर्घस्य
उत्वस्य च परत्वात् बाधकः भवति रेफादेशः, गुणस्य तु पूर्वविप्रतिषेधेन बाधकः भवति रेफादेशः। तस्मात् गुण दीर्घ उत्वानाम् अपवादः इत्यत्र प्रासादकाराणां मते अपवाद शब्दः बाधकपरः न तु अपवादपरः। उपलक्षणमपि न वर्तते, अपितु व्याप्य धर्मावच्छिन्नस्य अपवाद शब्दस्य व्यापक धर्मावच्छिन्ने अर्थे लक्षण। अपवाद शब्दस्य बाधके बाधकत्वं व्यापक धर्मः, अपवादत्वं व्याप्य धर्मः। यतोहि यत्र परत्वात् बाध्य बाधक भावः तत्रापि बाधकत्वं भवति, यत्र अपवादत्वात् बाधकता वर्तते तत्रापि बाधकत्वं वर्तते। अतः बाधकत्वम् उभयत्रापि, किन्तु अपवादत्वं तु यत्र येन नाप्राप्ति इति न्यायेन बाध्य बाधक भावः तत्रैव अपवादत्वं वर्तते इति अपवादत्वं व्याप्य धर्मः, बाधकत्वं व्यापक धर्मः। तर्हि सति तात्पर्ये व्याप्य धर्मावच्छिन्न वाचक पदस्य व्यापक धर्मावच्छिन्न वाचकत्वमपि अंगीक्रियते। अत्र तात्पर्यं वर्तते। तस्मात् अपवाद शब्दः बाधकपरः वर्तते, अपवाद शब्दः अपवादपरः नास्ति। बाधकता च पर विप्रतिषेधेन अर्थात् परत्वात् विप्रतिषेधे सति दीर्घ उत्वयोः बाधकता पूर्व विप्रतिषेधेन गुणस्य च बाधकता वर्तते इति प्रासादकाराणाम् आशयः। तद्भट्टोजि दीक्षितैः उच्यते तन्न सम्यक्, यतोहि पूर्व विप्रतिषेधेन बाधकता पर विप्रतिषेधेन बाधकता कदा वक्तुं शक्यते यत् उभयोः शास्त्रयोः पृथक् पृथक् सावकाशता स्यात् तदा एव। इदानीम् अचिररितः इत्यस्य क्वचिदपि सावकाशता न वर्तते। अतः विप्रतिषेधाभावादेव पूर्व विप्रतिषेधेन पर विप्रतिषेधेन वा अत्र बाधकता न संभवति। पठन्तु। पूर्व विप्रतिषेधः यत्र कुत्रापि उच्यते हाँ। तत्तावत् भासप्रामाण्यादि उच्यते। एवम् अत्र नुट् पूर्व विप्रतिषेधेन इत्यादि रीत्या तावत् परिगणितम् एवं यत्र यत्र परिगणितं तत्र तावत् पूर्व विप्रतिषेधः एवं अत्र पूर्व न परिगणितः न, अथ च उभयोः चारितार्थ्यमपि दर्शयितुं न शक्यते। विप्रतिषेधे एव पूर्वत्वात् बाधकत्वम् इष्यते खलु। यत् प्रासादकारेण शास्त्रम् नास्ति। अयमपि हेतुः दीक्षितनये दातुं शक्यते। अथ च सावकाशतापि नास्ति। तर्हि उपायस्य उपायान्तरा दोषकत्वेन अस्य ग्रन्थस्य खण्डने अस्य भाष्यादिषु परिगणनं न वर्तते। अयमपि हेतुः भवितुमर्हति। अथ च सावकाशतापि नास्ति। तस्मात् अयमपि सावकाशता भावे विप्रतिषेधः भवितुं न अर्हति इति अयमपि हेतुः वर्तते प्रासादकाराणां मतखण्डने। पठन्तु। रविधेः अचरितार्थत्वात् अचिररितः इति सूत्रेण विधीयमानस्य रादेशस्य क्वचिदपि चरितार्थता न वर्तते। अतः विप्रतिषेधः न जातः। तस्मात् पूर्व विप्रतिषेधेन पर विप्रतिषेधेन वा अत्र बाधकत्वं भवितुं न अर्हति। यतोहि अपवादत्वं न संभवति। यतोहि अत्र तद व्यक्तित्वमपि व्यापकतावच्छेद लिखन्तु। स्वघटक पद प्रयोज्य स्वघटक पद प्रयोज्य विषयता
विशिष्ट धर्मावच्छिन्न व्यापकतावत् विषयताकशास्त्रस्य स्वेन बाधः विषयता वैशिष्ट्यंच धर्मे स्वव्यापकतावच्छेदकत्व स्वव्यापकतावच्छेदकाव्यापकत्व इत्युभय संबंधेन स्वव्यापकतावच्छेदकाव्यापकत्व इत्युभय संबंधेन स्वव्यापकतावच्छेदकाव्यापकत्व द्वितीयः संबंधः। अत्र द्वितीय संबंधः न घटते यतोहि अचिररितः इति शास्त्रं प्रथमयोः पूर्वसवर्णे इति शास्त्रं बाधते खलु अपवादत्व पक्षे। अतः यदा बाधते तदा तद्व्यक्तित्वमपि व्यापकतावच्छेदकं भवति। यदा अचि इति अचिररितः इति सूत्रघटक अचि इति पदं प्रथमा द्वितीया विभक्ति संबंधी अचपरकम् एवं खलु, तर्हि प्रथमा द्वितीया विभक्ति घटक अचिपरतः अचिररितः इति शास्त्रस्य यदा यदा प्राप्तिः तदा तदा प्रथमयोः पूर्वसवर्णे दीर्घः इत्यस्य प्राप्तिः अस्ति न वा? कुत्र? अतः सावधानतया शृण्वन्तु। अचिररितः इति सूत्रघटक अचि इति पदं यथा प्रथमा द्वितीया विभक्ति घटक अचः बोधकं तदा अचिररितः इति शास्त्रस्य कुत्र प्रवृत्तिः? केवलं प्रथमा विभक्तौ द्वितीया विभक्तौ अजादि विभक्तौ परतः। तर्हि अचिररितः इति सूत्रस्य प्राप्ति स्थले प्रथमा विभक्ति द्वितीया विभक्त्योः अजाद्योः परयोः तत्र सर्वत्रापि प्रथमयोः पूर्वसवर्णः इति शास्त्रस्य प्राप्तिः अस्ति न वा? इदम् अवगतम्। इदानीं ङसि ङसोश्च इत्यत्रापि प्राप्तिः अस्ति इति न शङ्का करणीया, यतोहि अच् पदं प्रथमा द्वितीया विभक्ति घटक अचामेव बोधकं वर्तते। तर्हि तद्व्यक्तित्वमपि व्यापकतावच्छेदकं जातं। तस्य व्यापकं वर्तते अन्यतरत्वम् अन्यतमत्वम्। अतः अत्र तद्व्यक्तित्व व्यापकतावच्छेदकं तद्व्यक्तित्वं तद्व्यापकत्वमेव वर्तते अन्यतरत्वे अन्यतमत्वे अव्यापकत्वं न वर्तते। तस्मात् उभय संबंधेन वैशिष्ट्यं न जातम्। एकसत्त्वेपि द्वयं नास्ति इति रीत्या स्वव्यापकतावच्छेदकत्व स्वव्यापकतावच्छेदक अव्यापकत्व इत्युभय संबंधेन स्वघटकपद प्रयोज्य विषयता वैशिष्ट्यं धर्मे नागतं। तस्मात् अत्र बाधकता एव न अपवादता एव न संभवति। अवगतम्? यदा अत्र अज इति पदं तद् विभक्ति घटकावयव अज पदेन क्रियते तदा सः अपवादः न भवितुं शक्यते। अत्र रादेशे अपवादता वक्तुं न शक्यते, यतोहि इदानीम् अपवाद पदार्थः कः? तर्हि एतादृशः अपवाद पदार्थः स्वघटक पद प्रयोज्य विषयता विशिष्ट धर्मावच्छिन्न व्यापकतावत् विषयताक शास्त्रस्य स्वेन बाधः।
अयमेव अपवादः। तर्हि एतादृशः परिष्कृतः अपवादः एतादृशं परिष्कृतम् अपवादत्वं रादेशे न भवितुमर्हति। यः अपवादः अस्ति तस्य व्याप्यं स्यात् न तु व्यापकम् इत्येवं यथा अत्र न तथा। इदानीम् इदं विशिष्टं लक्षणं कृतम् अपवादस्य। तर्हि अपवादत्वं नाम एतादृशं परिष्कृतम् अपवादत्वं रादेशे भवितुं न अर्हति। तस्मात् अपवाद शब्दस्य प्रासादकारैः बाधकः इत्यर्थः कृतः, न तु अपवादः। अन्यथा प्रयोगः वर्तते अपवाद शब्दस्य, प्रासादकारैः अपवाद इत्यस्य अर्थः क्रियते बाधकः। एवञ्च पूर्व विप्रतिषेधेन पर विप्रतिषेधेन बाधकत्वम् इच्छन्ति प्रासादकाराः। कुतः? अपवादत्वं न संभवति। तर्हि अपवादस्य कीदृशं लक्षणं वर्तते यद् लक्षणम् अत्र न संघटते रादेशे, तल्लक्षणं वक्तव्यं खलु, तल्लक्षणम् उक्तम्। अस्तु, तर्हि कालान्तरे इदानीं मूलपङ्क्तिं पठन्तु, अनन्तरं बोधयामि। एकवारं लक्षणं पठित्वा आगच्छन्तु। हा हा ता विभक्तौ ओसि विभक्तौ च चरितार्थता अस्ति इति न चरितार्थता वक्तुं शक्यते यणागतार्थत्वात्। एवं खलु? समाप्त। हाँ वदन्तु वदन्तु। स्वघटक पद प्रयोज्य विषयता विशिष्ट धर्मावच्छिन्न व्यापकतावत् विषयताक शास्त्रस्य स्वेन बाधः। विषयता वैशिष्ट्यञ्च धर्मे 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 स्वव्यापकतावच्छेदक अव्यापक इत्युभयः न स्वव्यापकतावच्छेदकत्व स्वव्यापकतावच्छेदक अव्यापकत्व स्वव्यापकतावच्छेदक अव्यापक इत्युभय संबंधे अव्यापकत्व। पुनः एक बार। विषयता वैशिष्ट्यञ्च धर्मे स्वव्यापकतावच्छेदक न अव्यापकत्व स्वव्यापकतावच्छेदकत्व कोमा स्वव्यापकतावच्छेदकत्वम् इति एकः सम्बन्धः। हाँ द्वितीयश्च स्वव्यापकतावच्छेदकाव्यापकत्वम् इति द्वितीयः सम्बन्धः। सम्बन्धत्वं लेख्यं बुद्धम् एतत् अनलिखितं भवन्तः सर्वे लिखन्तु, किञ्चित् अभ्यासस्य आगच्छति। स्वव्यापकतावच्छेदकाव्यापकत्वं हाँ अव्यापकत्व इत्युभय संबंधेन। Thank you.